प्रदोषस्य समयः। एकदा चाणक्यः स्वस्मिन् उटज इव दृश्यमाने गृहे उपविश्य किमपि राजकीयं लेखं लिखन् आसीत्। तदा तत्र विदेशात् आगतः मेगस्तानीसः इति यात्रिकः आगतवान्। प्रथमं चाणक्यः तस्य स्वागतम् अकरोत्। अनन्तरम् अपृच्छत्, भवान् अत्र किमर्थम् आगतः? किं भवान् मम वैयक्तिकजीवनस्य विषये प्रष्टुम् आगतवान् अथवा राज्यस्य विषये वा इति अपृच्छत्। तदा मेगस्तानीसः अवदत्, अहं भवतः वैयक्तिकजीवनस्य विषये एव प्रष्टुम् आगतवान्। अहं तत् ज्ञातुम् अतीव उत्सुकः इति। तदा चाणक्यः उत्थाय यः दीपः तत्र प्रज्वलन् आसीत् तं दीपं निष्कास्य अन्यं दीपं तत्र आनीय स्थापयत्। चकितः मेगस्थानीसः अपृच्छत्, किमर्थम् एवं करोषि? कः व्यत्यासः अनयोः दीपयोः मध्ये इति। तदा चाणक्यः अवदत्, प्रथमः दीपः अस्य सर्वकारस्य धनेन क्रीतेन तैलेन प्रज्वलन् आसीत्। द्वितीयः दीपः मम वेतनस्य धनेन क्रीतेन तैलेन ज्वलति। यतः अधुना वयम् अस्माकं जीवनस्य विषये चर्चां कर्तुम् इच्छामः। सर्वकारस्य धनस्य उपयोगः अत्र साधु नास्ति इति सः अवदत्। एतादृशः प्रामाणिकः आसीत् चाणक्यः। शुभमस्तु।